अथ चतुर्थो अध्यायः। अब शकुन देखकर महाराज युधिष्ठिर का शंका करना और अर्जुन का द्वारका से लौटना। सूत उवाच संप्रस्थिते द्वारकायां जिष्णो बन्धो ददृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितम् व्यतीता कतिचिन्मासात् अस्तानाह्यात् ततोऽर्जुनः ददर्श घोररूपाणि निमित्तानि कुरुद्वहः कालस्य च गतिं रौद्रां विपर्यस्तद्दुर्धर्मिणः पापे यस्मिं नृणां वार्तां क्रोधलोभानृतात्मनां जिह्म प्राज्ञं व्यवहृतं साठ्यमिश्रं च सौहृदं पितृमातृसुहृद्भ्रात्रे दम्पतीनां च कलकनं निमित्तान्यत्यरिष्टानि काले त्वनुगते नृणां लोभाद्यद्धर्म प्रकृतिं दृष्टो वाचानुजं नृपः। युधिष्ठिर उवाच सम्प्रेषितो द्वारकायां जिष्णुर्बन्धो ददृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितम् गता सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतो नाहं वेदेदमञ्जसा अपि देवर्षिणां दिष्ट सकालोऽयमुपस्थितः यदात्मनोऽङ्गमाक्रीडम् भगवानुत्सिशिक्षते यस्मान्न सम्पदो राज्यम् दारा प्राणाकुलम् प्रजाः आसन सपत्न विजयो लोकाश्च यदनुग्रहात् पश्योत्पातान्नरव्याघ्र दिव्यान् भौमान् सदैहिकान् दारुणान् शंसतो दूरात् भयम् नो बुद्धिमोहनम् उर्वक्षि बाहवो मह्यम् स्फुरन्त्यङ्ग पुनः पुनः वेपतुश्चापि हृदये आराध्यास्यन्ति विप्रियम् शिवे शोद्यन्तमादित्यम् विरौत्यन्नलानना मामङ्गसारमे योऽयम् अभिरिद्भयभिरुवत् शस्तात् कुर्वन्ति मां सभ्यम् दक्षिणम् पशवो परे वाहश्च पुरुषव्याघ्र लक्षयैरुदतो मम मृत्युदूता कपोतोऽयम् उलोककम्पयन् मनः प्रत्यकूलश्च कुव्वाणे अनिन्द्रो शून्यमिच्छतः धूम्रादिश परिधय कम्पते भूसहाद्रिभिः निर्घातश्च महास्तात साकं च स्तनयित्नुभिः वायुर्वातिखरस्पर्शो रजसा विसृजंस्तमः असृग्वर्षन्ति जलदा बिभत्समिव सर्वतः सूर्यं हतप्रभं पश्य ग्रहमर्दं मिथो दिवि ससङ्कुलर्भूतगणे ज्वलिते इव रोदसे नद्यो नदाश्चक्षुविताः सरांसि च मनांसि च न ज्वलत्यग्निराज्येन कालोऽयं किं विधास्यते न पिबन्ति स्तनं वत्सा न दुह्यन्ति च मातरः रुदन्त्यश्रुमुखा गावो न ऋष्यन्त्यश्रुषावृजे दैवतानि रुदन्तेव स्विद्यन्ते युच्चलन्ति च इमे जनपदा ग्रामा पुरोद्यानाकराश्रमाः भ्रष्टस्त्रियो निरानन्दा किमगं दर्शयन्ति नः मन्य एतिर्महोत्पाते नूनं भगवतः पदे अनन्यपुरुषश्रीभिः हीना भूर्हत सौभगा यदि चिन्तयस्तस्य दृष्टारिष्टेन चेतसा राज्ञप्रत्यागमद्ब्रह्मन् यदुपुर्या कपिध्वजः तं पादयोर्निपतितम् अयथा पूर्वमातुरम् अधो वदनमं बिन्दून् सृजन्तं नयनाब्जयो विलोक्योद्विग्न हृदयो विच्छाय मनुजं नृपः पृच्छति स्म सुरिन् मध्ये संस्मरन्नादरेदितम्। युधिष्ठिर उवाच कच्चिदानर्तपुर्यां नः स्वजना सुखमासते मदभोज दशार्हार्ह सात्वतान्धक्कवृष्णयः शूरो मातामह कच्चित् स्वस्त्यास्ते वाथमारिषः मातुला सानुजा कच्चित् कुशल्या न कदुन्दुभिः सप्तस्वसारस्तत्पत्न्यो मातुलान्या सहात्मजाः आसते सस्नुषा क्षेमम् देवकी प्रमुखा स्वयम् कच्चिद् राजाहुको जेवत्यसत्पुत्रोऽस्य चानुजः हृदे कससुतो क्रूरो जयन्तगदसारिणाः आसते कुशलम् कच्चित् ये च शत्रुजितादयः कच्चिदास्ते सुखम् रामो भगवान् सात्वताम् प्रभुः प्रद्युम्न सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयो निरुद्धो वर्धते भगवानुत सुसेनश्चारुधिष्णश्च साम्बो जाम्बवते सुतः अन्ये च काष्णिप्रवरा
सपुत्रा ऋषभादयः तथैवानुचरा शौरे श्रुतदेवोद्धवादयः सुनन्दनन्दशेषज्ञा ये चान्ये सात्वतर्षभाः अपि स्वस्थास्तते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलम् अस्माकम् बद्धसौहृदाः भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायाम् सुखमास्ते सुहृद्वृतः मङ्गलाय च लोकानाम् क्षेमाय च भवाय च आस्ते यदकुलाम्भोधा वाद्योऽनन्तसखा पुमान् यद्बाहुदण्डगुप्तायाम् स्वपुर्याम् यदवोर्चिताः क्रीडन्ति परमानन्दम् महापौरुषिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयो द्वष्टसहस्रयोषितः निर्जित्य सङ्ख्ये त्रिदशास्तदाशिषु हरन्ति वज्रायुधवल्लभोचिताः यद्बाहुदण्डाभ्युदयानुजेभिनो यदुप्रवीराह्यकुतो भयामुः अधिक्रमन्त्यङ्घ्रिभिराहताम् बलात् सभाम् सुधर्मासुरसत्तमोचिताम् कच्चित्ते नामयम् तात भ्रष्टतेजा विभासि मे अलब्धमानो वज्ञातः किम् वा तात चिरोषितः कच्चिन्नाभिहतो भावे शब्दादिभिरमङ्गलैः न दत्तमुक्तमर्थिभ्यः आशया यत्प्रतिश्रुतम् कच्चित्त्वम् ब्राह्मणम् बालम् गाम् वृद्धम् रोगिणम् स्त्रियम् शरणोपसृतम् सत्त्वम् नात्याक्षे शरणप्रदः कच्चित्त्वम् नागमो गम्याम् वासकृताम् स्त्रियम् पराजितो वात भावान् उत्तमिर्नासमै पथे अपि स्वित्पर्यभुङ्क्तास्त्वम् सम्भोज्यान् वृद्धबालकान् जुगुप्सितम् कर्म किञ्चित् कृतवान् न यदक्षमम् कच्चित् पृष्ठतमे नाथ हृदयेनात्मबन्धुना शून्योऽस्मि रोहितो नित्यम् मन्यसेतेऽन्यथा नरुक् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे युधिष्ठिरवितर्को नाम 14 अध्यायः। अथ 15 अध्यायः। कृष्ण विरह व्यथित पांडवों का परीक्षित को राज्य देकर स्वर्ग से धारना। सूत उवाच एवं कृष्ण सखा कृष्णो भ्रात्रा राज्ञा विकल्पितः नानाशङ्कास्पदम् रूपम् कृष्ण विश्लेषकर्षितः शोकेन शुष्यद्वद्दन् हृत्सरोजो हतप्रभः विभुम् तमेवानुध्यायन् शक्नोपतिभाषितुम् कृच्छ्रेण संस्तभ्यसु च पाणिना मृज्यनेत्रयो परोक्षेण समुन्नद्ध प्रणयोत्कण्ठ्यकातरः सख्यम् मैत्रीम् सौहृदम् च सारथ्यादिषु संस्मरन् नृपमग्रमित्याह बाष्पगद्गया गिरा। अर्जुन उवाच वञ्चितोऽहम् महाराज हरिणा बन्धुरूपेण येन मे पहृतम् तेजो देवविस्मापनम् महत् यस्य क्षणवियोगेन लोको ह्यप्रियदर्शनः उक्थेन रहितो ह्येष मृतका प्रोच्यते यथा यत्संश्रयात् द्रुपदः गेहमुपागतानाम् राज्ञाम् स्वयंवरमुखे स्मर दुर्मदानाम् तेजोहृतम् खलु मयापि हतश्च मत्स्यः सज्जे कृतेन धनुषादि गता च कृष्ण यत्सन्निधावहमखो खाण्डवमग्नयेता मिन्द्रम् च सामरगणम् तरसा विजित्य लब्धा सभामय कृताद्भुत शिल्पमाया दिग्भ्यो हर नृपतयो बलिमध्वरेते यत्तेजसा नृपशिरोऽङ्घ्रिमहन्मखार्थे आर्योऽनुजस्तव गजायुत सत्त्ववेद्यः तेनाहृता प्रमथनाथ मखाय भूप यन्मोचितास्तदनयन् बलिमध्वरेते पत्न्यास्तवादिमकल्पितमहाभिषेक श्लाघ्यष्टचारुकबरम् कितवै सभायाम् स्पष्टम् विकेद्य पदयो पतिताश्रुमुख्या यस्तन् श्रियो कृतहतेश विमुक्तकेश यो नो जुगोपवनमेत्य दुरन्तकृच्छ्रात् दुर्वाससूरिविहितादयुताग्रभुग्यः शाकान्नशिष्टमुपयुज्य यतस्त्रिलोकीम् तृप्ता ममस्तम् सलिले बनिमग्रसङ्गः यत्तेजसाथ भगवान् युधिशूलपाणे विस्मापिता स गिरिजोऽस्त्रमदान्निजम् मे अन्येऽपि चाहममुनैव कलेवरेण प्राप्तो महेन्द्रभवने महदासनार्धम् तत्रैव मे विहरतो भुजदण्डयुग्मम् गाण्डीव लक्षणमरातिवधाय देवाः
सेन्द्राश्रिता यदनुभावितमाजबेढ तेनाहमद्यमुषिता पुरुषेण भूम्ना यद बान्धव कुर्बलाब्धिमनन्तपारम् एको रथेन तत्रेऽहमताद्य सत्त्वम् प्रत्याहृतम् बहुधनम् च मया परेषाम् तेजास्पदम् मणिमयम् च हृतम् शिरोभ्यः यो भीष्मकर्ण गुरुशल्य च मुष्वधभ्र राजन्यवर्य रथमण्डलमण्डितासु अग्रे चरो मम विभो रथयोत्थपाना मायुर्मनांसि च दृशा सह ओज आर्च्छत् यद्दोषुमा प्रणिहितम् गुरुभीष्मकर्णन् नृपतिर्गतः शलसैन्धवबाह्व्यकाद्यै अस्त्राण्यमोघमहिमानि निरूपितानि नोपस्पृशुर्निहरिदासमिवासुराणि सोते वृता कुमतिनात्मद ईश्वरो मे यत्पादपद्ममववाय भजन्ति भव्या मां श्रान्तवाहमरयोऽर्थिनो भवेष्ठम् न प्राहरन् यदनुभावनिरस्तचित्ताः नरमाल्युदाररुचिरस्मितशोभितानि हे पार्थ हेऽर्जुन सखे कुरु नन्दनेते सञ्जल्पितानि नरदेव हृदि स्पृशानि स्मर्तुर्लुठन्ति हृदयम् मम माधवस्य सय्यासनाटन विकथन भोजनादे स्वैक्याद्भयस्सरितवानिति विप्रलब्धः सख्युः सखैव पितृवत्तनयस्य सर्वम् सेहे महान्महितया कुमतेरघम् मे सोऽहम् नृपेन्द्ररहिता पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अध्वन्युरुक्रममरिग्रहमङ्गरक्षन् गोपेरसद्भिरबलेव विनिर्जितोऽस्मि तद्वै धनुस्त इषवासरथो हयास्ते सोऽहम् रथे नृपतयो यत आनमन्ते सर्वम् क्षणेन तदभूत सदेशरेस्तम् भस्मन्हुतम् कुहकराद्धमिवोक्तमूष्याम् राजन्स्त्वया विपृष्टानाम् सुहृदाम्ना सुहृत्पुरे विप्रशाप विमूढानाम् निघ्नताम् मुष्टिभिर्मिथः वारुणीम् मदिराम् पेत्वा मन्दोन्मथितचेतसाम् अजानतामिवान्योऽयम् चतो पञ्चावशेषिताः प्रायेणैतद्भागवत ईश्वरस्य विचेष्टितम् मिथो निघ्नन्ति भूतानि भावयन्ति शयन्मितः जलोकसाम् जले यद्वन् महान्तो दन्त्यणीयसः दुर्बलान् बलिनो राजन् महान्तो बलिनो मितः एवम् बलिष्ठिर्यदुभे महद्भिर्तरान् विभुः यदुभिरन्योऽयम् भूभारान् सञ्जहारः देशकालार्थयुक्तानि हत्तापोपशमानि च हरन्ति स्मरतश्चित्तम् गोविन्दाभिहितानि मे सूत उवाच एवम् चिन्तयतो जिष्णो कृष्णपादसरोरुहम् सौरहादेनाति गाढेन शान्तासीद् विमला मतिः वासुदेवान् गृह्योद्यान परिबृंहितरङ्घसा भक्त्या निर्मथिताशेष कषायधिषणोऽर्जुनः गीतम् भगवता ज्ञानम् यत्तत् सङ्ग्राममूर्धने कालकर्मतमोरुद्धम् पुनरध्यगमद्विभुः विशोको ब्रह्म सम्पत्त्या सञ्छिन्नद्वैत संशयः लीन प्रकृतितैर्गुण्यात् अलिङ्गत्वादसम्भवः निशम्य भगवन्मार्गम् संस्थाम् यदकुलस्य च स्वपथाय मतिम् चक्रे निवृतात्मा युधिष्ठिरः पृथापनुसृत्त धनञ्जयोदितम् नाशम् यदूनाम् भगवद्गतिम् च ताम् एकान्तभक्त्या भगवत्यदुक्षजे निवेशितात्मोपराम संस्कृते यया हरद्भुवो भारम् ताम् तनुम् विजहावजः कण्टकम् कण्टकेनैव द्वयम् चापेशितुः समम् यथा मत्स्यादिरूपाणि धत्ते जय्याद् यथा नटः भूभारक्षपितो येन जहो तच्च कलेबरम् यदा मुकुन्दो भगवान् माम् महीम् जहो स्वतन्वाम् श्रवणीय सत्कथा तदा हरे वा प्रतिबुद्धचेतसा मधर्महेतो कलिरन्ववर्तत युधिष्ठिरस्तत्परिसर्पणम् बुध पुरे च राष्ट्रे च गृहे तथात्मनि विभाव्य लोभान्वितजिह्महिंसना व्यधर्मचक्रम् गमनाय पर्यधात् स्वराट्पौत्रम् विनयिनम् आत्मान सुसमम् गृणे तोयनेव्यापतिम् भूमे अभ्यसिञ्चज्जाह्वहे मथुरायाम् तथा वज्रम् शूरसेनपतिम् ततः प्राजापत्यम् निरूप्येष्टिम् अग्नेन पिबतेश्वरः विसृज्य तत्र तत्सर्वम् दुकूलवलयादिकम् निर्ममो निरहङ्कार सञ्छिन्नाशेषबन्धनः वाचम् जुहाव मनसे
तत्प्राण इतरे च तम् मृत्यावपानम् सोत्सर्गम् तम् पञ्चत्वे यजो हवेत् त्रित्वे हुत्वात पञ्चत्वम् तच्चैकत्वे जुहुन्मुनिः सर्वमात्मन्यजुहवेत् ब्रह्मण्यात्मानमव्यये चेरवासान्निराहारो बद्धवाङ्मुक्तमूर्धजः दर्शयन्नात्मनो रूपम् जडोन्मत्तपिशाचवत् अनपेक्षमाणो निरगात् शृण्वन् बधिरो यथा उदेचिम् प्रविवेशासाम् गतपूर्वम् महात्मभिः हृदि ब्रह्म परम् ध्यायन् अवर्तेत यतो गतः सर्वे तमनु निर्जग्मु भ्रातर कृतनिश्चयाः कलेनाधर्ममित्रेण दृष्ट्वा स्पृष्टा प्रजा भुवे ते साधुकृत सर्वार्था ज्ञात्वात्यन्तिकमात्मनः मनसा धारयामासु वैकुण्ठचरणाम्बुजम् तद्ध्यानोक्तिद्रया भक्त्या विशुद्धदिषणा परे तस्मिन्नारायणपदे एकान्तमतयो गतिम् अवापुर्दुर्वापान्ते असद्भिर्विषयात्मभिः विधोतकल्मषास्थाने विरजेनात्मनेपहे विदुरोऽपि परित्यज्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्त पितृभिः स्वच्छयम् ययौ द्रौपदे च तदाज्ञाय पतेनामनपेक्षताम् वासुदेवे भगवते एकान्तमतिरापतम् य श्रद्धये तद्भगवत्प्रियाणाम् पाण्डवसुतानाम् मिति सम्प्रयाणाम् शृणोत्यलम् स्वस्तयनम् पवित्रम् लब्ध्वा हरौ भक्तिमुपेति सिद्धिम् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे पाण्डवस्वर्गारोहणम् नाम 15 अध्यायः। अथ 16 अध्यायः परीक्षित की दिग्विजय तथा धर्म और पृथ्वी का संवाद। सूत उवाच ततः परीक्षित द्विजवर्य शिक्षया महिम् महाभागवत शशासः यथा हि सूत्यामभिजातको विदाः समादिशन् विप्रमहद्गुणस्तथा स उत्तरस्य तनया मुपयेम इरावतीम् जन्मे जयादिश्चतुर तस्यामुत्पादयत्सुतान् आजहाराश्वमेधास्त्रीन् गङ्गायाम्भोर्दक्षिणान् शारद्वतम् गुरुम् कृत्वा देवा यत्राक्षिगोचराः निजग्राहो जसा वीर कलिम् दिग्वजये क्वचित् नृपलिङ्गधरम् शूद्रम् घ्नन्तम् गोमिथुनम् पदा। शौनक उवाच कस्य हेतुर्निजग्राह कलिम् दिग्विजये नृपः नृदेव चिन्नदृक्शूद्रक् योऽसौ गाम्यापदाहनत् तत् कथ्यतम् महाभाग यदि कृष्णकथाश्रयम् अथवा स्यापदाम्भोज मकरन्दलिहंसताम् किमन्ये रसदालापे रायसो यदसद्व्ययः क्षुद्रायुषान्नृणामङ्गम् मर्त्यानामृतमिच्छताम् इहोपहूतो भगवान् मृत्युषामित्रकर्मणि न कश्चिन् म्रियते तावत् यावदास्त इहान्तकः एतदर्थम् हि भगवान् आहूत परमर्षिभिः अहो नृलोके पीयेत हरिलीलामृतम् वचः मन्दस्य मन्दप्रज्ञस्य वयो मन्दायुषश्च वै निद्रया ह्रियते नक्तम् दिवा च वृथकर्मभिः। सूत उवाच यदा परीक्षित कुरुजाङ्गले वसत् कलिम् प्रविष्टम् निजचक्रवर्तिते निशम्य वार्तामनति प्रियाम् ततः शरासनम् संयुगशोण्डिरा ददे स्वलङ्कृतम् श्यामतुरङ्गयोजितम् रथम् मृगेन्द्रध्वजमाश्रितः पुरात् वृतो रथाश्वद्विपते युदुक्तया स्वस्थेनया दिग्विजयाय निर्गता भद्राश्वम् केतुमालम् च भारतम् चोत्तरान् कुरुन् किम् पुरुषादीनि वर्षाणि विजित्य जगृहे बलिम् तत्र तपोपसृणवानः स्वपूर्वेषाम् महात्मनाम् प्रगीयमाणम् च यशः कृष्णमाहात्म्यसूचकम् आत्मानम् च परित्रातम् अश्वत्थाम्नोऽस्त्रतेजसः स्नेहम् च वाष्णिपार्थाणाम् तेषाम् भक्तिम् च केशवे तेभ्यः परमसन्तुष्ट प्रीत्युज्जृम्भृतलोचनः महाधनानि वासांसे ददौ हारान् महामनाः सारथ्यपारसदसेवन सख्यदौत्या
वीरासनानुगमनस्तव न प्रणाम स्निग्धेषु पाण्डुषु जगत्प्रणतिं च विष्णु भक्तिं करोतु नृपतिश्चरणारविन्दे तस्यैवं वर्तमानस्य पूर्वेषां वृत्तिमन्वहम् नाति दूरे किलाश्चर्यं यदासीत् तन्निबोध मे धर्मापदे केन चरन् विच्छायामुपलभ्यगाम् पृच्छति स्माश्रुवदनां बिभत्सामिव मातरम्। धर्म उवाच कच्चिद् भद्रेणामयमात्मनस्ते विच्छायासिम्लायते शन्मुखेन आलक्ष्ये भवते मन्तराधिम् दूरे बन्धुं शोचसे कञ्चनाम्ब पादैर्न्यूनं शोचसे मैकपादम् आत्मानं वा वृषलैर्भोक्षमाणम् आहो सुरादिन् हतयज्ञभागान् प्रजा उतस्मिन् मघवत्यवर्षते अरक्ष्यमाणा स्त्रिय उर्विबालान् शोचस्थयो दूर्षादैरिवार्तान् वाचं देवीं ब्रह्मकुले कुकुर्मन् ब्रह्मण्यराजकुले कुलाग्रान् किं छत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वातैरवरोपितानि इतस्ततो वासनपानवासः स्नानव्ययान्वोन्मुखजीवलोकम् यद्वम्बते भूरिभरावतार कृतावतारस्य हरिर्धरित्रे अन्तर्हितस्य स्मरते विसृष्टा कर्माणि निर्वाण विलम्बितानि इदं ममाचक्षतवाधिमूलम् वसुन्धरे येन विकर्षितासे कालेन वाते बलिनां बले यसा सुरार्चितं किं हतमं वसो भगम् धरण्युवाच भवान् हि वेद तत्सर्वम् येन मां धर्मानुपृच्छसे चतुर्भिर्वर्तसे येन पादिर्लोकसुखावहे सत्यं शौचं दया क्षान्तिं त्याग सन्तोष आर्जवम् शमोदमस्तपसाम्यं तितिक्षोपरतिश्रुतम् ज्ञानं विरक्तिरैश्वर्यं शौर्यं तेजो बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्ते धैर्यं मादर्वमेव च प्राग्गल्भं प्रस्त्रयशीलं सह ओजो बलं भगः गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिर्मानो नहङ्कृतिः एते चान्ये च भगवन् नित्या यत्र महागुणाः प्रार्थ्या महत्त्वमिच्छद्भिः न वियन्ति स्म कर्हिचित् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतं शोचामि रहितं लोकं पाप्मना कलिनेक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमम् देवान् पितॄन् ऋषीन् साधून् सर्वान् वर्णास्तथाश्रमान् ब्रह्मादयो बहुतितं यदपाङ्गमोक्ष कामस्तपस्तमचरन् भगवत्प्रपन्नाः शास्त्रे स्ववासमरविन्दवनं विहाय यत्पादसो भगमलं भजतेऽनुरक्ता तस्याहमब्जकुलिशाङ्कुशकेतुकेतै श्रीमत्पदैर्भगवता समलङ्कृताङ्गे तेनत्यरोच उपलभ्य तदो विभोक्तिम् लोकान् समां विसृजद्दुत्मयन्ति तदन्ते यो वै ममातिभरमासुरवंशराज्ञा मक्षौहिणे शतमपानुददात्मतन्त्र त्वां दोस्तमूनपदमात्मनि पौरुषेण सम्पादयन् यदसुरं मम विभ्रदङ्गम् का वा सहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः स्थैर्यं समानमहरन् मधुमानिनीनाम् रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः तयोरेवं कथयतो पृथिवी धर्मयोस्तदा परेक्षिन्नाम राजर्षे प्राप्त प्राचीं सरस्वतीम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पृथिवी धर्मसंवादो नाम षोडशो अध्यायः। अथ सप्तदशोऽध्यायः। महाराज परीक्षित द्वारा कलियुग का दमन। सूत उवाच तत्र गोमिथुनं राजा हन्यमानमनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्छनं वृषं मृणालधबलं मेहन्तमिव बिभ्यतं वेपमानं पदैकेन सेदन्तं शूद्रताडितं गां च धर्मदुगां दीनां वृषं शूद्रपदाहतां बिभत्सां साश्रुवदनां क्षामां यवसमिच्छतीं प्रपच्छ रथमारूढ कार्तस्वरपरिच्छदं मेघगम्भीरया वाचा समारोपितकार्मुकः कस्त्वं मच्चरणे लोके बलाद्धंस्य बलान् बले
नरदेवोऽसि वेषेण नटवत्कर्मण द्विजः यस्त्वम् कृष्णे गते दूरम् सह गाण्डीव धन्वना शोच्योऽस्य शोच्यान् रहसे प्रहरन् वधमर्हसे त्वाम् वा मृणाल धबला पादैर्न्यून पदाचरन् वृषरूपेण किम् कश्चित् देवो न परिखेदयन् न जातु पौरवेन्द्राणाम् दुर्दण्ड परिरम्भिते भूतलेऽनुपत्यन्त्यस्मिन् विना ते प्राणिनाम् शुचः मा सौरभेयानुशुचो व्येतु ते वृषलाद्भयम् मा रोदेरम्ब भद्रम् ते खलानाम् महिषास्तरे यस्य राष्ट्रे प्रजा सर्वा स्रस्यन्ते साध्वसाधुभिः तस्य मत्तस्य नश्यन्ते कीर्तयायुर्भगो गतिः एष राज्ञाम् परो धर्मो ह्यार्ता नामार्ते निग्रहः अत एनम् वधिष्यामि भूतद्रुहमसत्तमम् को वृश्चत्तव पादास्त्रीन् सौरभेय चतुष्पदा मा भूवस्त्वादृशा राष्ट्रे राज्ञाम् कृष्णानुवर्तिनाम् आख्याहि वृषभद्रम् वः साधु नाम कृताग्रसाम् आत्मवैरोप्यकर्तारम् पार्थानाम् कीर्तिदूषणम् जनेनागस्त्यघम् जुञ्जन् सर्वतोऽस्य च वद्भयम् साधूनाम् भद्रमेव स्यात् असाधुदमने कृते अनागस्विह भूतेषु य आगस्कृन्निरङ्कुशः आहर्तस्मि भुजम् साक्षात् दमर्तस्यापि साङ्गदम् राज्ञो हि परमो धर्म स्वधर्मस्थानुपालनम् शासतोऽन्यान् यथा शास्त्रम् अनापद्युक्पथान्यः धर्म उवाच एतद् वा पाण्डवेयानाम् युक्तमार्ताभयम् वचः येषाम् गुणगणे कृष्णो दौत्यादो भगवान् कृतः न वयम् क्लेशबीजाने यतस्यो पुरुषर्षभ पुरुषम् तम् विजानेम वाक्यभेदविमोहिताः केचिद् विकल्पवसना आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रत्यर्क्याद् निर्देश्यात् दितिकेष्वपि निश्चयः अत्रानुरूपम् राजर्षे विमृश सुमनीषया सूत उवाच एवम् धर्मे प्रवदते स सम्राट् द्विजसत्तम समाहितेन मनसा विखेद पर्यचष्टमम् राजोवाच धर्मम् प्रवेशि धर्मज्ञ धर्मोऽसि वृषरूपधृक् यद धर्मकृतस्थानम् सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनम् गतिरगोचरा चेतसो वचसाश्चापे भूतानामित निश्चयः तपः शौचम् दया सत्यम् इति पादाकृते कृताः अधर्माशस्तयो भग्ना स्मयसङ्गमतेस्तव इदानीम् धर्मपादस्ते सत्यम् निर्वर्तयेद्यतः तम् जिगृक्षत्य धर्मोऽयम् अनृतेनेधितः कलिः इयम् चाभुर्भगवता न्यासितोरुबरास्थते श्रीमद्भिस्तत्पदनासे सर्वतः कृतकौतुका शोचत्यश्रुकला साध्वे दुर्भगे बोज्जिताधुना अब्रह्मण्या नृपव्याजा शूद्रा भोक्ष्यन्ति माम्यते इति धर्मम् महिम् चैव सान्त्वयित्वा महारथः निशातमा ददे खड्गम् कलये धर्महेतवे तम् जगांसुमभिप्रेत्य विहाय नृपलाञ्छनम् तत्पादमूलम् शिरसा समगाद्भयविह्वलः पतितम् पादयोर्वेरः कृपयादेन वत्सलः शरण्यो नावधेच्छोक्य आह चेदम् हसन्निव राजोवाच न ते गुडाकेशयशोधराणाम् बद्धाञ्जलिर्वै भयमस्ति किञ्चित् न वर्तितव्यम् भवता कथञ्चन क्षेत्रे मदेये त्वमधर्मबन्धुः त्वाम् वर्तमानम् नरदेवदेहे श्वनु प्रवृत्तो यमधर्मपूगः लोभो नृतम् चौर्यमनार्यमन्धो ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यम् तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मा वर्ते यत्र यजन्ति यज्ञे यज्ञेश्वरम् यज्ञवितान विज्ञा यस्मिन् हरिर्भगवान् यज्यमान यज्ञामूर्ते यजताम् शन्तनोते कामानमोघास्थिरजङ्गमानाम् अन्तर्बहिर्वायुरिवैष आत्मा स्तूत उवाच परीक्षितैव माद्दिष्ट सकलिर्जातवे पतः तमुद्यतासि माहेतम् दण्डपाणिमिवोद्यतम् कलिर्वाच
यत्र क्वचन वत्स्यामि सार्वभौमतवाज्ञया लक्षये तत्र तत्रापि त्वामातेषु सरासनम् तन्मे धर्मभृताम् श्रेष्ठ स्थानम् निर्देष्टुमर्हसि यत्रैव नियतो वत्स्य आतिष्ठसेऽनुशासनम्। सूत उवाच अभ्यर्थिस्तदा तस्मै स्थानानि कलये ददौ द्योतम् पानम् स्त्रियसून यत्राधर्मश्चतुर्विधः पुनश्च याचमानाय जातरूपमदत् प्रभुः ततो नृतम् मदम् कामम् रजो वैरम् च पञ्चमम् अमूनि पञ्चस्थानानि ह्यधर्म प्रभवः कलिः औत्तरेयेण दत्तानि निवसत्तन्निदेशकृत् अथैतानि न सेवेत बुभुषु पुरुषः क्वचित् विशेषतो धर्मशीलो राज्ञा लोकपतिर्गुरुः वृषस्य नष्टान् स्त्रीन् पादान् तपा शौचम् दयाम्यते प्रतिसन्दद् आश्वास्य महिम् च समवर्धयत् स एष एतर्यद्यास्त आसनम् पार्थिवोचितम् पितामहेनोपन्यस्तम् राज्ञारण्यम् विवक्षिता आस्ते धुना स राजर्षिः कौरवेन्द्रश्रेयोल्लसन् गजावहे महाभाग चक्रवर्ती बृहच्छ्रवाः इत्थम् भूतानुभावोऽयम् अभिमन्युः सुतो नृपः यस्य पालयतः क्षोणे योऽयम् सत्राय दीक्षिता। इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे कलिनिग्रहो नाम 17 अध्यायः। अथ 18 राजा परीक्षित को श्रृंगी ऋषि का श्राप। सूत उवाच यो वै द्रोण्यस्त्र विप्लुष्टो न मातुरुदरे मृतः अनुग्रहात् भगवता कृष्णस्याद्भुतकर्मिणः ब्रह्मकोपोत्थिताद्यस्तु तक्षकात् प्राणविप्लवात् न सम्मुमोहोरुभयात् भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गम् विज्ञाताजितसंस्थितिः वैयासके जहो शिष्यो गङ्गायाम् स्वकलेवरम् नोत्तमश्लोकवार्तानाम् जुषताम् तत्कथामृतम् स्यात् सम्भ्रमोऽन्तकालेऽपि स्मरताम् तत्पदाम्बुजम् तावत् कलिर्न प्रभवेत् प्रविष्टोऽपेह सर्वतः यावदेशो महानुर्व्याम् अभिमन्यव एकराट् यस्मिन्नहन् यज्ञेव भगवानुत्ससर्जगाम् तदैवेहानुवृत्तो सा अवधर्म प्रभवः कलिः नानुद्वेष्टि कलिम् सम्राट् सारङ्ग इव सारभुक् कुशलान्यासु सिद्ध्यन्ते नेतराणि कृतानि यत् किम् नु बालेषु शूरेण कलिनाथैरभीरुणा अप्रमत्ता प्रमत्तेषु यो वृकोनिषु वर्तते उपवर्णितमेतद्वः पुण्यम् परीक्षितम् मया वासुदेव कथोपेतम् आख्यानम् यद पृच्छत या या कथा भगवत कथनीयोरुकर्मणः गुणकर्माश्रया पुम्भे संसेव्यास्ता बुभूषिभिः ऋषयः ओचुः सोतजेव समासौम्य शाश्वतिर्विशदम् यशः यस्त्वम् शंससि कृष्णस्य मर्त्यानाममृतम् हिनः कर्मण्यस्मिन्न नाश्वासे धूम्रात्मनाम् भवान् आपाययति गोविन्द पादपद्मासवम् मधु तुलया मल्लवेनापे न स्वर्गम् न पुनर्भवम् भगवत्सङ्गस्य मर्त्यानाम् किमुताशिषः को नाम तृप्येदरसवित्कथायाम् महत्तमेकान्तपरायणस्य नान्तगुणानाम गुणन्न जग्मो योगेश्वराये भवपादमुख्याः तन्नो भवान् वै भगवत्प्रधानो महत्तमेकान्तपरायणस्य हरेरुदारम् चरितम् विशुद्धम् शुश्रूषसाम्नो वितनोत विद्वन् स वै महाभागवतः परीक्षेत् येनापवर्गाख्यमदभ्रबुद्धिः ज्ञानेन वैयासकि शब्दतेन भेजे खगेन्द्रध्वजपादमूलम् तन्नः परम् पुण्यमसंवृतार्थम् आख्यानमत्यद्भुतयोगनिष्ठम् आख्यायनम् तच्चरितोपपन्नम् पारीक्षितम् भागवताभिरामम्। सूत उवाच
अहो वयम् जन्मभृतोऽद्यः स्म वृद्धानुवृत्त्यापि विलोम जाता दोष्कुल्यमाधिम् विदनोति शीघ्रम् महत्तमानामभिधानयोगः कुतः पुनर्गृणतो नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्तशक्तिर्भगवाननन्तो महद्गुणत्वाद्यमनन्तबाहुः एतावतालम् ननु सोच्यतेन गुणैरसाम्यान्न शशायनस्य हित्वेतरान् प्रार्थयतो विभूते यस्साङ्घ्रिरेणुञ्जुषतेन भेप्सो अथापि यत्पादनखावसृष्टम् जगद्विरिञ्चोपहृतार्णहार्णम्ब तेषम् पुनात्यन्ततमो मुकुन्दात् को नाम लोके भगवत्पदार्थः यत्रानुरक्ता सहसैव धीरा व्यपोह्य देहाद्दिषु सङ्गमूढम् व्रजन्ति तत्पारमहंस्यमन्त्यम् यस्मिन्न हिंसोपशमम् स्वधर्मः अहम् हि पृष्टोर्यमणो भवद्भिः राचक्ष आत्मा वगमोऽत्र यावान् नभ पतन्त्यात्मसमम् पतत्रिण तथा समम् विष्णुगतिम् विपश्चितः एकदादनुरुद्यम्य विचरन् मृगयाम् वने मृगानुगतः श्रान्त क्षुदितस्तितृशोभृतम् जलाशयमचक्षाण प्रविवेशत्तमाश्रमम् ददर्श मुनिमासेनम् शान्तम् मिलितलोचनम् प्रतिरुद्धेन्द्रिय प्राणम् मनोबुद्धिमुपारतम् स्थानत्रयात्परम् प्राप्तम् ब्रह्मभूतमविक्रयम् विप्रकीर्णजटाच्छन्नम् रौरवेणाञ्जनेन च विशोष्यतालुरुदकम् तथा भूतमयाचत अलब्धतृणभूम्याते रसम् प्राप्तार्घ्यसोनृतः अवज्ञातमिवात्मानम् मन्यमानश्चुकोपः अभूतपूर्वसहसा क्षुडत्रेभ्यामर्दितात्मनः ब्राह्मणम् प्रत्यभूत ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्मर्षेरंसे गता सुमुरङ्गम् रुषा विनिर्गच्छ धनुष्कोट्या निधाय पुरमागमत् एष किम् द्रविताशेष कर्णो मीलिते क्षणः मृषा समाधिराहोस्वेत् किम् नु स्याच्छत्रबन्धुभिः तस्य पुत्रोऽति तेजस्वे विहरन् बालकोर्भके राज्ञागम् प्रापितम् तातम् श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मपालानाम् पीत्वाम् बलिभुजामिव स्वामिन्यगम् यद्दासानाम् द्वारपालम् शुनामिव ब्राह्मणे छत्रबन्धुर्ः द्वारपालो निरूपितः स कथम् तद्गृहे द्वास्थ स्वबाण्डम् भोक्तुमर्हति कृष्णे गते भगवते शास्त्रर्युपथगामिनाम् तद्भिन्नसेतु नाद्याहम् शास्मि पश्यत मे बलम् इत्युक्त्वा रोषताम् राक्षो वयस्यान् ऋषिबालकः कौशिक्याप उपस्पृश्य वाग्वर्जम् विस्रसृजः इति लङ्घितमर्यादम् तक्षक सप्तमे हनि दङ्क्षते स्म कुलाङ्गारम् चोदितो मे ततद्रुहम् ततोऽभ्येत्याश्रमम् बालो गले सर्पकलेबरम् पितरम् वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोदः स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा स्वांसे मृतोरगम् विसृज्य पुत्रम् पप्रच्छ वत्स कस्माद्धिरोद्दिशे केन वा तेऽपि कृतम् इत्युक्ता सान्यवेदयत् निशम्य सप्तम् मतदर्हम् नरेन्द्रम् स ब्राह्मणो नात्मजमभ्यनन्तत् अहो बताङ्हो महदज्ञते कृतम् अल्पीयसी द्रोह उरुर्दमोद्धृत नवेन्द्रभिर्नरदेवम् पराख्यम् सम्मातुर्महर्यस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राण्यकुतो भया प्रजाः अलक्ष्यमाणे नरदेव नाम्ने रथाङ्गपाणा वयमङ्गलोकः तदा हि चौरप्रचुरो विनङ्क्षते अरक्षमाणो विवरोथ भक्षणात् तदद्य न पापमुपैत्य नन्वयम् यन्नष्टनाथस्य वसुर्विलुम्पकात् परस्परम् ग्रन्थि शपन्ति वृञ्जते पशुंस्त्रियोऽर्थान् पुरुदस्य वो जनाः तदार्यधर्मश्च विलीयते नृणाम् वर्णाश्रमाचारयुतस्त्रयीमयः ततोऽर्धकामाभिनिवेशितात्मनाम् शूनाम् कपीनामिव वर्णसङ्करः धर्मपालो नरपते स तु सम्राट् बृहत्सभाः साक्षान् महाभागवतो राजर्षि हयमेधयाट्
क्षुत्रिट्श्रमयुतो देनो नैवास्मच्छापमर्हते अपापेषु सभृत्येषु बालेनापक्वबुद्धिना पापम् कृतम् तद् भगवान् सर्वात्मा क्षन्तुमर्हते तिरस्कृता विप्रलब्धा शप्ता हता अपे नास्य तत्प्रतिकुर्वन्ते तद्भक्ता प्रभवोऽप्यः इति पुत्रकृताघेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवागम् तदचिन्तयत् प्रायशः साधवो लोके परिर्द्वन्द्वे स्वयोजिताः न व्यथयन्ति न हृष्यन्ते यत आत्मा गुणाश्रयः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे विप्रशापोपलम्भनम् नाम 18 अध्यायः। अथ 19 अध्यायः। परीक्षित का अनशन व्रत और सुखदेव जी का आगमन। सूत उवाच महेपतिस्त्वत तत्कर्म गर्ह्यम् विचिन्तयन्नात्मकतम् सुदुर्मनाः अहो मया नीचमनाद्यवत्कृतम् निरागसे ब्रह्मणि गूढतेजसे ध्रुवम् ततो मे कृतदेव देहनात् दुरत्ययम् व्यसनम् नाति दीर्घात् तदस्तु कामम् त्वगनिष्कृताय मे यथा न कुर्याम् पुनरेव मद्धा अद्यैव राज्यम् बलमृद्धकोशम् प्रकोपिता ब्रह्मकुलानलो मे दहत्व भद्रस्य पुनर्न मे भूत् पापीयसे धीर्द्विजदेव गोभ्यः सचिन्तयन् नित्यमथा शृणोत्यथा मुने सुतोक्तो नृतिस्तक्षकाख्य स साधुमेनेन चिरेण तक्षका नलम् प्रसक्तस्य विरक्तिकारणम् अथो विहाये ममोचुम् च लोकम् विमर्शितो हे यतया पुरस्तात् कृष्णाङ्ग्रसेवामधे मन्यमान उपाविशत् प्रायममर्त्य नद्याम् या वै लसच्छ्रे तुलसे विमिश्र कृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्रे पुनाति लोकान्नुभयत्र शेषान् कस्ताम् न सेवेत मरिष्यमाणः इति व्यवच्छिद्यः स पाण्डवेय प्रायोपवेशम् प्रति विष्णुपद्याम् दद्यो मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनम् पुनाना महानुभावा मुनयस्तशिष्याः प्रायेण तीर्थाभिगमापदेशै स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रिर्वसिष्ठश्च वनः शरद्वा नरिष्टनेमिर्भृगुरङ्गिराश्च पराशरो गादिसुतोऽथ राम उतथ्य इन्द्र प्रमदेद्मबाहो मेधातिथिर्देवल आर्ष्णिषेणो भारद्वाजो गौतमः पिप्पलादः मैत्रेय और वाक्कवश कुम्भयोनि द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षि वर्या राजर्षि वर्या अरुणादयश्च नानार्षय प्रवरान् समेता नभ्यर्च राजा शिरसा ववन्दे सुखोपविष्टेष्वथ तेषु भूय कृतः प्रणाम स्वचिकीर्षितम् यत् विज्ञापयामास विविक्तचेता उपस्थितोऽग्रे विगृणीत पाणिः राजोवाच अहो वयम् धन्यतमा नृपाणाम् महत्तमानुग्रहणीयशीलाः राज्ञम् कुलम् ब्रह्मणपादशौचात् दूराद् विसृष्टम् बत गर्ह्य कर्म तस्यैव मेघस्य परावरेशो व्यासक्तचित्तस्य गृहे स्वभिक्षणम् निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमाशु धत्ते तम्मोपयातम् प्रतयन्तो विप्रा गङ्गा च देवे धृतचित्तमीशे द्विजोपसृष्टा कुहकस्तक्षको वा दशत्वलम् गायत विष्णुगाथाः पुनश्च भूयात् भगवत्यनन्ते रते प्रसङ्गश्च तदाश्रयेषु महस्सु याम् यामुपयामि सृष्टिम् मैत्रस्तु सर्वत्र नमो द्विजेभ्यः इति स्म राज्याध्यवसाय युक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्या स्वसुतनस्तभारः एवम् च तस्मिन् नरदेवदेहे प्रायोपविष्टे दिवि देवसङ्घाः प्रशस्य भूमो व्यकिरन् प्रसूनै मुदा मुहुर्दुन्दुभयश्च नेदुः महर्षयो वै समुपागता ये प्रशस्ति साध्वित्यनुमोदमानाः ऊचु प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपम्
न वा इदम् राजर्षिवर्यचित्रम् भवत्सु कृष्णम् समनुव्रतेषु यद्यासनम् राजकिरीटजुष्टम् सद्यो जहुर्भगवत्पार्श्वकामाः सर्वे वयम् तावतिहास्म यद्य कलेवरम् यावदसौ विहाय लोकम् परम् विरजस्कम् विशोकम् यास्त्यत्यम् भागवत प्रधानः आश्रुत्य तद्विगणवच परीक्षेत् समम् मधुच्युद्गुरुच्यावलीकम् आभाषतेनानभिनन्द्य युक्तान् शुश्रूषमाणश्चरितानि विष्णोः समागता सर्वत एव सर्वे वेदा यथा मूर्तिधरास्त्रिपिष्ठे नेहाथवा मुक्त च कश्चनार्थ ऋते परानुग्रहमात्मशीलम् ततश्च वपृच्छमिमम् विपृच्छे विश्रव्य विप्र इति कृत्यतायाम् सर्वात्मना म्रियमाणेश्च कृत्यम् शुद्धम् च तत्रामृतशताभियुक्ताः तत्राभवत् भगवान् व्यासपुत्रो यद्रेच्छया गामटमानोऽनपेक्षः अलक्षलिङ्गो निजलाभतुष्टो वृतश्च बालैरवधूतवेषः त्वम् द्व्यष्टवर्षम् सुकुमारपाद करोरुबावंसकपोलगात्रम् चावाद्यताक्षोन्नसतुल्यकर्ण शुभ्राननम् कम्बसुजातकण्ठम् निगूढजत्रुम् पृथुतुङ्गवक्षसा मावर्तनाभिम् बलिवल्गोदरम् च दिगम्बरम् वक्त्रविकीर्णकेशम् प्रलम्बबाहुम् स्वमरोत्तबाभम् श्यामम् सदापि च वयोङ्गलक्ष्म्या स्त्रीणाम् मनोज्ञम् रुचिरस्मृतेन प्रत्युत्थ्रास्ते मुनयः स्वासनेभ्य तल्लक्षणाज्ञा अपि गूढवर्चसम् स विष्णुरातोत्थितय आगताय तस्मै सपर्याम् शिरसा जहार ततो निवृत्ताय बुधास्त्रयोर्भका महासने सोपविवेश पूजितः स संवृतस्तत्र महन्महीयसाम् ब्रह्मर्षिराजर्षि देवर्षि सङ्घे व्यरोचतालम् भगवान् यथेन्दो ग्रहर्चतारा निकरे परेतः प्रशान्तमासेन मकुण्ठमेधसम् मुनिम् नृपम् भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्नापहिता कृताञ्जलि नत्वा गिरासो नृतयान्वपृच्छत् परीक्षिदुवाच अहो अद्य वयम् ब्रह्मन् सस्येभ्याक्षत्रबन्धवः कृपया तिथिरूपेण भवद्भिस्तीर्थका कृताः येषाम् संस्मरणात् पुंसाम् सद्य सुद्यन्ति वै गृहाः किम् पुनम् दर्शनस्पर्श पादशौचासनाद्दिभिः सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसाम् विष्णुरिव सुरेतराः अपि मे भगवान् प्रेत कृष्ण पाण्डुसुतप्रियः पैतृष्वसेय प्रीत्यर्थम् तद्गोत्रस्यात्तबान्धवः अन्यथा ते व्यक्तगते दर्शनम् न कथम् नृणाम् नितराम् म्रियमाणानाम् संसिद्ध्यस्य वनय्यसः अतः पृच्छामि संसिद्धिम् योगिनाम् परमम् गुरुम् पुरुषस्येह यत्कार्यम् म्रियमाणस्य सर्वथा यच्छ्रोतव्यमथो जप्यम् यत्कर्तव्यम् नृभिः प्रभो स्मर्तव्यम् भजनीयम् वा ब्रूहि यद्वा विपर्ययम् नूनम् भगवतो ब्रह्मन् गृहेषु गृहमेधिनाम् न लक्ष्यते व्यवस्थानम् अपि गोदोहनम् क्वचित् सूत उवाच एवमाभाषितः स्पृष्टः स राज्ञाश्लक्ष्ण्याग्र्या प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्याम् पारमहंस्याम् संहितायाम् प्रथमस्कन्धे शुकागमनम् नाम 19विंशोऽध्यायः इति प्रथमस्कन्धः समाप्तः। हरिः ओम् तत्सत्। हरिः ओम् तत्सत्। हरिः ओम् तत्सत्। ओम् तत्सत्। श्रीगणेशाय नमः। श्रीमद्भागवत महापुराणम् द्वितीयः स्कन्धः अथ प्रथमोऽध्यायः। ध्यान विधि और भगवान के विराट स्वरूप का वर्णन। ओम नमो भगवते वासुदेवाय। श्रीशुक उवाच वरे ज्ञाने सते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मत पुंसाम् श्रोतव्यातिषु यः परः श्रोतव्यातेन राजेन्द्र नृणाम् सन्ति सहस्रशः
अपश्यतामात्मतत्त्वम् गृहेषु गृहमेधिनाम् निद्रया ह्रियते नक्तम् व्यबाह्येन च वावयः दिवाचार्थे हया राजन् कुटुम्बभरणेन वा देहापत्यकलत्रादे स्वात्मसैन्यश्वसत्स्वपि तेषाम् प्रमत्तो निधनम् पश्यन्नपि न पश्यते तस्माद्भारत सर्वात्मा भगवान्नीश्वरो हरिः श्रोतव्य कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भयम् एतावान् साङ्ख्ययोगाभ्याम् स्वधर्म परिनिष्ठया जन्मलाभ परम् पुंसाम् अन्ते नारायण स्मृतिः प्रायेण मुनयो राजन् निवृता विदिशेषतः निर्गुण्यस्था रमन्ते स्म गुणानुकथने हरेः। इदम् भागवतम् नाम पुराणम् ब्रह्म संहितम् अधेतवान् द्वापरादौ पितुर्द्वैपायनादहम् परिनिष्ठितोऽपि निर्गुण्य उत्तमश्लोकलीलया गृहेत चेता राजरसे आख्यानम् यदधेतवान् तदहम् तेऽभिधास्यामि महापौरुषिको भवान् यस्य श्रद्दधतामाशो स्यान्मुकुन्दे मतिः सते एतन्निर्विद्यमानानाम् इच्छतामकुतो भयम् योगिनाम् नृपनिर्णेतम् हरिर्नामानुकीर्तनम् किम् प्रमत्तस्य बहुबे परोक्षिरहायने ह्रिः वरम् मुहूर्तम् विदितम् घटेत श्रेयसे यतः खट्वाङ्गो नाम राजरसे ज्ञात्वे यत्तामिहायुषः मुहूर्तात् सर्वमुत्सृज्य गतवान् भयम् हरिम् तावप्येतर्हि कौरव्य सप्ताहम् जीवितावधिः उपकल्पय तत्सर्वम् तावद्यत्साम्परायिकम् अन्तकाले तु पुरुष आगते गतसाध्वसः छिन्द्यादसङ्गशस्त्रेण स्पृहाम् देहेऽनुयेच्यतम् गृहात् प्रव्रजितो धीर पुण्यतीर्थजलाप्लुतः शुचो बिभिक्ति आसेनो विधिवत्कल्पितासने अभ्यसेन्मनसा शुद्धम् त्रिवृद्धब्रह्माक्षरम् परम् मनो यच्छेज्जितः श्वासो ब्रह्मबीजमवस्मिरन् नियच्छेद्विषयेभ्योक्षान् मनसा बुद्धिसारथिः मनः कर्मभिराक्षिप्तम् शुभार्थे धारयद्धिया तत्रैकावयवम् ध्यायेत् दव्युच्छिन्नेन चेतसा मनोर्निर्विषयम् युक्त्वा तथा किञ्चन न स्मरेत् पदम् तत्परमम् विष्णो मनो यत्र प्रसेदते रजस्तमोऽभ्याप्माक्षिप्तम् विमूढम् मन आत्मनः यच्छेधारणया धीरौ हन्ति या तत्कृतम् मलम् यस्याम् सन्धाद्यमाणायाम् योगिनो भक्तिलक्षणः आशु सम्पद्यते योग आश्रमम् भद्रमीक्षतः राजोवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरे दाशो पुरुषस्य मनोमलम् श्रीशुक उवाच जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धाय रेद्धिता विशेषस्तस्य दोहोऽयम् स्थविष्ठश्च स्थवीयसाम् यत्रेदम् दृश्यते विश्वम् भूतम् भव्यम् भवच्च सत् अण्डकोशे शरीरेऽस्मिन् सप्तावर्णसंयुते वैराजः पुरुषो योऽसौ भगवान् धारणाश्रयः पातालमेतस्य हि पादमूलम् पठन्ति पाष्णे प्रपदे रसातलम् महातलम् विश्वसृजोतगुल्फौ तलातलम् वै पुरुषस्य जङ्घे द्वे जानुने सुतलम् विश्वमूर्ते हृद्वयम् वितलम् चातलम् च महीतलम् तज्जगनम् महीपते नभस्थलम् नाभिसरो गृह्णन्ते उरस्थलम् ज्योतिरनेकमस्य ग्रीवामहर्वदनमवोजनस्य तपोरराटिम् विदुरादिपुंसः सत्यम् तु शीर्षाणि सहस्रशीर्ष्णः इन्द्रादयो बाहव आहुरुस्रा कर्णो दिशा श्रोत्रमुमुष्य शब्दः नासत्यदस्रौ परमस्य नासे घ्राणोऽस्य गन्धो मुखमग्निरिद्धः द्यौरक्षणे चक्षुरभूत्पतङ्गः पक्ष्माणि विष्णोरहने उभे च तद्भ्रो विजृम्भ परमेष्ठिधिष्ण्या मापोऽस्य तालो रस एव जिह्वा छन्दांसनन्तस्य शिरो गृह्णन्ते दष्टायमस्नेह कला द्विजाने हासो जनुन्मादकरे च माया दुरन्त सर्गो यदपाङ्गमोक्षः व्रीडोत्तरोष्ठोद्धर एव लोभो
धर्मस्तनो धर्मपथोऽस्य पृष्ठम् कस्तस्य मेढ्रम् वृषणौ च मित्रौ कुक्षे समुद्राग्रयोस्ते सङ्घाः नद्योऽस्य नाड्योऽथ तनूरुहाणे महीरुहा विश्वतनुर्नृपेन्द्र अनन्तवेद्या स्वसितम् मातरिस्व गतिर्वय कर्म गुणप्रवाहः एषस्य केशान् विदुरम्बुवाहान् वासस्तु सन्ध्याम् कुरुवर्य भूम्नः अव्यक्तमाहुर्हृदयम् मनश्च स चन्द्रमा सर्वविकारकोशः विज्ञानशक्तिम् महिमा मनन्ते सर्वात्मनोऽन्तःकरणम् गिरित्रम् अश्वाश्वतर्युष्ट्रगजानखाने सर्वे मृगा पशवः श्रोणिदेशे वयांसि तद्व्याकरणम् विचित्रम् मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारणाप्सरः स्वरस्मृतिरसुरानेकवेद्यः ब्रह्माननम् क्षत्रभुजो महात्मा विडोरुङ्ग्रघृतकृष्णवर्णः नानाविधाभिज्जगणोपपन्नो द्रव्यात्मक कर्मवितानयोगः इयान सा विश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषिस्तविष्ठे मनस्त्वबुद्ध्या न यतोऽस्ति किञ्चित् स सर्वधे वृत्त्यनुभूत सर्व आत्मा यथा स्वप्नजनेक्षितैकः तम् सत्यमानन्दनिधिम् भजेत नान्यत्र सज्जेत् यत आत्मपातः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे महापुरुषसंस्थानुवर्णने प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः भगवान के स्थूल और सूक्ष्म रूपों की धारणा तथा क्रम मुक्ति और सद्यो मुक्ति का वर्णन। श्री शुक उवाच एवं पुरा धारणयात्मयोनिः नष्टा स्मृतिम् प्रत्यवरुध्य तुष्टात् तथा ससर्जेतममोघदृष्टे यथाप्ययात् प्राग्व्यवसाय बुद्धिः शाब्दस्य हि ब्रह्मण एष पन्था यन्नाम विर्ध्याद्यतिथेरपार्थे परिभ्रमस्तत्र न विन्दतीर्थान् मायामये वासनयाशयानः अतः कविर्नाम सुयावदर्थः स्यादप्रमत्तोऽव्यवसाय बुद्धिः सिद्धिन्ययाथेन यतेत तत्र परिश्रमम् तत्र समीक्षमाणः सत्याम् चितो किम् कशिपो प्रयासे बाहो स्वसिद्धेह्युपबर्हणे किम् सत्यञ्जलो किम् पुरोधान्नपात्र्या दिग्वल्कलादौ सति किम् दुकूले चीराणि किम् पथि न सन्ति दिशन्ति भिक्षाम् नैवाङ्घ्रिपा परभृता सरितोऽप्यशुष्यन् रुद्धा गुहा किमजितोऽवति नोपसन्नान् कस्मात् भजन्ति कवयो धन दुर्बधान्तान् एवं स्वचित्ते स्वत एव सिद्ध आत्मा प्रियोऽर्थो भगवाननन्तः तम् निर्वृतो नियतार्थो भजेत संसार हेतो परमश्च यत्र कस्ताम् तनादृत्य परानुचिन्ता मृते पशु न सतिम् नाम युञ्जात् पश्यञ्जन पतितम् वैतरण्याम् स्वकर्मजान् परितापाञ्जुषाणम् केचित् स्वदेहान्त हृदायवकाशे प्रदेशमात्रम् पुरुषम् वसन्तम् चतुर्भुजम् कञ्जरथाङ्गशङ्ख गदाधरम् धारणया स्मरन्ते प्रसन्नवक्त्रम् नलिनायते क्षणम् कदम्बकिञ्जलकपिशङ्गवाससम् लसन् महारत्न हिरण्मयाङ्गदम् स्फुरन् महारत्न किरीटकुण्डलम् उनिद्रहृत् पङ्कजकर्णिकालये योगेश्वरा स्थापित पादपल्लवम् श्रीलक्ष्मणम् कौस्तुभरत्नकन्दरम् अम्लान लक्ष्म्यावनमालयाचितम् विभूषितम् मेखलयाङ्गुलीयके महाधनिर्णोपुरकङ्कणादिभिः स्निग्धाम्बलाङ्कुञ्चित नीलकुन्तले विरोचमानान् हासपेशलम् अदीनलीला हसितीक्षणोल्लसत् भ्रूभङ्ग संसोचित भूर्यनुग्रहम् ऐच्छद् चिन्तामयमेनमेश्वरम् यावन् मनोधारण यावतिष्ठते एकैकशृङ्गान्निधयानुभावयेत् पादाद्यावद्धसितम् गदाभृतः जितम् जितम् स्थानमपोह्य धारयेत् परम् परम् शुद्धयतिभिर्यथा यथा यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे द्रष्टरि भक्तियोगः तावत् स्तवेया पुरुषस्य रूपम् क्रियावसाने प्रयतः स्मरेत स्थिरम् सुखम् चासनमाश्रितो यते यदा जिहासुरिमङ्गलोकम् काले च देशे च मनो न सज्जेत् प्राणान् नियच्छिन् मनसा जितासुः मनः स्वबुद्ध्या मलया नियम्य
क्षेत्रज्ञ एताम् निरेदतात्मने आत्मानमात्मन्यवरुध्य धीरो लब्धोपशान्तिर्विरमेत कृत्यात् न यत्र कालो निमिषाम् परप्रभो कुतो नु देवा जगताम् य ईशिरे न यत्र सत्त्वम् न रजस्तमश्च न वै विकारो न महान् प्रधानम् परम् पदम् वैष्णवमामनन्ति तद् यन्नेति नेतीत्यदुतत्सशिक्षिवः विसृज्य दौरात्म्यमनन्यसो हृदा हृदोपगुह्यार्ह पदम् पदे पदे इत्थम् मुनिस्तो परमेद्व्यवस्थितो विज्ञानदृग्वेद्यसुरन्दिताशयः स्वपाठ्निनापेड्य गुदम् ततो निलम् स्थानेषु षड्सु न मयेज्जितक्लम नाभ्याम् स्थितम् हृद्यधिरोप्य तस्मात् उदानगत्योरसितम् न येन मुनेः ततोऽनुसन्धाय धिया मनस्वे स्वतालुमूलम् शनकैर्नयेत तस्माद्भ्रुवोरन्तमुपन्नयेत निरुद्धसप्तायतनोऽनपेक्षः स्थित्वा मुहूर्ता धर्मकुटदृष्टे निर्विद्यमूर्धन् विसृजेत् परम् गतः यदि प्रयास्यन् नृपपारमिष्ठम् वैहायसानामुत यद्विहारम् अष्टाधिपत्यम् गुणसन्निवाये सहेव गच्छेन् मनसेन्द्रियैश्च योगेश्वराणाम् गतिमाहुरन्त बर्हिस्त्रिलोक्या पवनान्तरात्मनाम् न कर्मभिस्ताम् गतिमाप्नुवन्ते विद्यातपो योगसमाधिभाजाम् वैश्वानरम् याति विहाय सा गतः सुषुम्नया ब्रह्मपथेन शोचिता विधूतकलखोत हरेरुदस्तात् प्रयाति चक्रम् नृपशेषुमारम् तद्विश्वनाभिम् त्ववितर्त्य विष्णो रणीयसा विरजेनात्मनैकः नमस्कृतम् ब्रह्मविदामुपेते कल्पायुषो यद्विबुधा अथो अनन्तस्य मुखानलेन दन्दय्यमानम् सनिरीक्ष्य विश्वम् निर्याति सिद्धेश्वरजुष्टधिष्णम् यद्वैपरिद्धम् तदुपारमिष्ठम् न यत्र शोको न जरा न मृत्यो नातिन्न चोद्वेगऋते कुतश्चित् यच्चित्ततोदकृपयानिदम् विदाम् दुरन्त दुःख प्रभवानुदर्शनात् ततो विशेषम् प्रतिपद्य निर्भय तेनात्मनापो नलमूर्तिरत्वरन् ज्योतिर्मयो वायुमपेत्य काले वायात्मनाखम् बृहदात्मलिङ्गम् घ्राणेन गन्धम् रसनेन वैरसम् रूपम् दृष्टा स्वसनम् त्वचैव श्रोत्रेण चोप्यत्य नभो गुणत्वम् प्राणेन चाकोतिमुपैति योगे सभूत सूक्ष्मेन्द्रियसन्निकर्षम् मनोमयम् देवमयम् विकार्यम् संसाद्य गत्या सहतेन याते विज्ञानतत्त्वम् गुणसन्निरोधम् तेनात्मनात्मानमुपैति शान्तम् आनन्दमानन्दमयोऽवसाने एताम् गतिम् भागवतीम् गतो यः स वै पुनर्नेह विसज्जतेऽङ्गः एते श्रुते ते नृपवेदगेते त्वयाभिपृष्टेह सनातने च ये वै पुरा ब्रह्मण आह पृष्ट आराधितो भगवान् वासुदेवः न यतोऽन्यस्ति वपन्था विशत संसृताभ्यः वासुदेवे भगवते भक्तियोगो यतो भवेत् भगवान् ब्रह्म कास्नेयम् त्रिरन्वीक्षमनेशया तदद्यवस्यत कूटस्थो रतिरात्मन यतो भवेत् भगवान् सर्वभूतेषु लक्षितः स्वात्मना हरिः दृश्यैर्बुद्ध्यादिभिर्द्रष्टा लक्षणैरनुमापकै तस्मात् सर्वात्मना राजन् हरि सर्वत्र सर्वदा श्रोतव्य कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् पिबन्त ये भगवत आत्मनस्तताम् कथामृतम् श्रवणपुटेषु सम्भृतम् पुनन्ति ते विषयविदोषिताशयम् वृजन्ति तच्चरणसरोरुहान्तिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे पुरुषसंस्थानवर्णनम् नाम द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः कामनाओं के अनुसार विभिन्न देवताओं की उपासना तथा भगवत भक्ति के प्राधान्य का निरूपण। श्री शुक उवाच एवमेतन्निगदितम् पृष्टवान् यद्भवान् मम नृणाम् यन्म्रियमाणानाम् मनुष्येषु मनीषिणाम् ब्रह्मवर्चसकामास्तु यजेत् ब्रह्मणस्पतिम् इन्द्रमिन्द्रियकामस्तु प्रजाकाम प्रजापतिम् देवीम् मायाम् तु श्रीकाम तेजसकामो विभावसुम्
वसुकामो वसून् रुद्रान् वीर्यकामोऽथ वीर्यवान् अन्याद्यकामस्त्वदतिम् स्वर्गकामोदिते सुतान् विश्वान् देवान् राज्यकाम साध्यान् संसाधको विशाम् आयुषकामोऽश्विनो देवो पुष्टिकाम इलाम् यजेत् प्रतिष्ठाकामः पुरुषो रोदसी लोकमातरौ रूपाभिकामो गन्धर्वान् स्त्रीकामोऽप्सर उर्वशीम् आधिपत्यकामः सर्वेषाम् यजेत् परमेष्ठिनम् यज्ञम् यजेत यशस्काम कोशकाम प्रचेतसम् विद्याकामस्तु गिरिशम् दाम्पत्यार्थम् उमाम् सतीम् धर्मार्थ उत्तमश्लोकम् तन्तुम् तन्वन् पितॄन् यजेत् रक्षाकाम पुण्यजनान् ओजस्कामो मरुद्गणान् राज्यकामो मनून् देवान् निर्वृतिम् त्वविचरन् यजेत् कामकामो यजेत् सोमम् अकाम पुरुषम् परम् अकाम सर्वकामो वा मोक्षकाम उदारधेः तीव्रेण भक्तियोगेन यजेत् पुरुषम् परम् एतावानेव यजताम् इह निःश्रेयसोदयः भगवत्यचलो भावो यद्भागवत सङ्गतः ज्ञानम् यदा पठनिर्वृत्तगुणोर्मिचक्रम् आत्मप्रसाद उत यत्र गुणेष्वसङ्गः कैवल्यसम्मतिपतस्त्वत भक्तियोगः को निर्वृतो हरिकथासु रतिम् न कुर्यात् शौनक उवाच इत्यभिव्याहृतम् राजा निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयो वैयासकिमृषि कविम् एतच्छुश्रूषाम् विद्वन् सूतनोर्हसि भाषितुम् कथा हरिकथोदर्का सताम् स्युः सदसि ध्रुवम् स वै भागवतो राजा पाण्डवेयो महारथः बालक्रीडनकै क्रीडन् कृष्णक्रीडाम् य आददे वैयासकिश्च भगवान् वासुदेवपरायणः उरुगाय गुणोदारा सताम् स्युर्हि समागमे आयुर्हरति वै पुंसाम् उद्यन्नस्तम् च यन्नसौ तस्यर्थे यक्षणो नेता उत्तमश्लोकवार्तया तरव किम् न जीवन्ते वस्त्रा किम् न सुसन्त्युतः न खादन्ते न मेहन्ते किम् ग्रामपशवो परे स्वविड्वराहोष्ट्रखरे संस्तुभ पुरुषः पशुः न यत्कर्णपथोपेतो जातु नाम गदाग्रजः बिलेबतोरुक्रम विक्रमान् ये न शृण्वत कर्णपुटे नरस्य जिह्वासते दार्दुर्के वसूत न चोपगायत् सुरगाय गाथा भारपरम् पट्टकिरीटजुष्टम् अप्युत्तमाङ्गम् न नमेन् मुकुन्दम् शावौ करो नो कुरुतः सपर्याम् हरिर्लसत् काञ्चन कङ्कणो वा बर्हायते ते नयने नराणाम् लिङ्गानि विष्णु निरीक्षतो ये पादो नृणाम् तो द्रुमजन्म भाजो क्षेत्राणि नानुव्रजतो हरेर्यो जीवम् च वो भागवताङ्घ्रिरेणुम् न जातुमर्त्योऽभिलभेत यस्तु श्रीविष्णुपाद्यामनुजस्तुलस्य श्वसञ्छवो यस्तु न वेदगन्धम् तदश्मसारम् हृदयम् वचेदम् यद्गृह्यमाणिर्हरिनामधेये न विक्रियेताथ यदा विकारो नेत्रे जलम् गात्रस्रोहे सुहर्षः अथाभिधेयङ्गमनोऽनुकूलम् प्रभाससे भागवत प्रधानः यदा ह वैयासकिरात्मविद्या विशारदो नृपतिम् साधु पृष्टः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। राजा का सृष्टि विषयक प्रश्न और सुखदेव जी का कथारंभ। सूत उवाच वैयासकेरिति वच तत्त्वनिश्चयमात्मनः उपधार्यमतिम् कृष्णे औत्तरे यसतिम् व्यधात् आत्मजाया सुतागार पशुद्रविणबन्धुषो राज्ये च विकले नित्यम् विरूढाम् ममताम् जहो पप्रच्छ चेमये यादम् येन माम् पृच्छ सत्तमा कृष्णानुभावश्रवणे श्रद्दधानो महात्मना संस्थाम् व्यज्ञाय सन्न्यस्य कर्मत्रैवर्गिकम् च यत् वासुदेवे भगवते आत्मभावम् दृढम् गतः राजोवाच समे चैनम् वचो ब्रह्मन् सर्वज्ञस्य तवानघ तमो विषेद्यते मह्यम् हरे कथयत कथाम्
भूय एव विवेत्सामे भगवानात्ममायया यथेदं सृजते विश्वं दुर्विभाव्यमधीश्वरे यथा गोपायते विभुर् यथा संयच्छते पुनः यां यां शक्तिमुपाश्रित्य पुरुषक्ति परः पुमान् आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरेरद्भुतकर्मणः दुर्विभाव्यमिवा भाते कविभिश्चापि चेष्टितम् यथा गुणास्तु प्रकृते युगवत्क्रमशोऽपि वा बिभ्रते भूरिशस्त्वेक कुर्वन् कर्माणि जन्मभिः विचिकित्सितमेतन्मे ब्रवीतु भगवान् यथा शाब्दे ब्रह्मणि निष्णाता परस्मिश्च भवान् खलु सूत उवाच इत्युपामन्त्रितो राज्ञा गुणानुकथने हरेः हृषीकेशमनुस्मृत्य प्रतिवक्तुम् प्रचक्रमे श्रीशुक उवाच नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीत शक्तित्रतयाय देहिनाम् अन्तर्भवायानुपलक्ष्यवर्त्मने भूयो नमः सद्व्रजनच्छिदे सता मसम्भवायाखिल सत्त्वमूर्तये पुंसाम् पुनः पारमहंस्य आश्रमे व्यवस्थितानाम् मनुमृग्ददासुसे नमो नमस्ते वृषभाय सात्वताम् विदोरकाष्ठाय मुहुक्वयोगिनाम् निरस्तसाम्यातिशयेन राधसा स्वधामने ब्रह्मणि रंसते नमः यत्कीर्तनम् यस्मरणम् यदीक्षणम् यद्वन्दनम् यच्छ्रवणम् यदर्हणम् लोकस्य सद्यो विधनोति कल्मषम् तस्मै सुभद्रक् स्रवसे नमो नमः विचक्षणा यच्चरणोपसादनात् सङ्गम् व्युदस्योभयतोऽन्तरात्मनः विदन्ति हि ब्रह्मगतिम् गतक्लमा तस्मै सुभद्रस्रवसे नमो नमः तपस्विनो दानपरायशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमम् न विन्दन्ति विना यदर्पणम् तस्मै सुभद्रस्रवसे नमो नमः किरातहूणन्द्रपुलिन्दपुलकसा आभीरकङ्का यवनाखसादयः येन्ये च पापा यदुपाश्रयाश्रयाः सुद्यन्ति तस्मै प्रभविष्णवे नमः स एष आत्मात्मवतारधीश्वर स्त्रयीमयो धर्ममयस्तपोमय गतव्यलेकैरजशङ्करादिभिः वितक्यलिङ्गो भगवान् प्रसेदताम् श्रियापतिर्यज्ञपते प्रजापते धियम् पतिर्लोकपतिर्धरापतिः पतिर्गतेश्चान्दकवृष्टिसात्वताम् प्रसीदताम् मे भगवान् सताम् गतिम् यदङ्ग्रविद्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः वदन्ति चेतत्कवयो यथा रुचम् समे मुकुन्दो भगवान् प्रसेदताम् प्रचोदिता तेन पुरा सरस्वते वितन्वताजस्य सतिम् स्मृतिम् हृदि स्वलक्षणा प्रादुरभूत्किलास्यतः समे ऋषीणाम् वृषभम् प्रसीदताम् भूतिर्महद्भिर्य इमा पुरो विभो निर्मायशेते यदमूषपूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशेष्ठ भगवान् वचांसि मे नमस्तस्मै भगवते वासुदेवाय वेधसे पपरज्ञानमयम् सौम्या जनमुखाम्बुरुहासवम् एतदेवात्मभूराजन् नारदाय विपृच्छते वेदगर्भोऽभ्यधात् साक्षात् यदाह हरिरात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे चतुर्थो अध्यायः। अथ पञ्चमोऽध्यायः। सृष्टिवर्णन्। नारद उवाच देवदेव नमस्तेस्तु भूतभावनपूर्वज तद्विजानेहि यज्ञानम् आत्मतत्त्वनिदर्शनम् यद्रूपम् यदधिष्ठानम् यथा सृष्टमिदम् प्रभो यत्संस्थम् यत्परम् यच्च तत्तत्त्वम् वद तत्त्वतः सर्वम् ह्येतत् भवान् वेद भूतभव्य भवत्प्रभुः करामलकवद् विश्वम् विज्ञानावसितम् तव यद्विज्ञानो यदाधारो यत्परस्त्वम् यदामकः एकः सृजसि भूतानि भूतैरेवात्ममायया आत्मन् भावयसेतानि न पराभावयन् स्वयम् आत्मशक्तिमवष्टभ्य ऊर्णनाभिर्वक्लमः नाहम् वेद परम् ह्यस्मिन् नापरम् न समम् विभो नामरूपगुणैर्भाव्यम् सदसत् किञ्चिदन्यतः स भवानचरद्घोरम्
यत्तपस्सु समाहितः तेन खेदयसे नस्त्वम् पराशङ्काम् प्रयच्छसे एतन्मे पृच्छत सर्वम् सर्वज्ञ सकलेश्वर विजानेहि यथेवेदम् अहम् बुद्धेऽनुशासितः ब्रह्मोवाच सम्यग् कारुणिकस्येदम् वत्सते विचिकित्सितम् यदहम् चोदितः सौम्या भगवद्वेद्यदर्शने नानृतम् तव तच्चापे यथा माम् प्रब्रवेशि भो अभिज्ञाय परम् मत्ता एतावत्त्वम् यतो हि मे येन स्वरोचिसात् विश्वम् रोचितम् रोचयाम्यहम् यथार्कोऽग्निर्यथा सोमो यथार्क्ष्यग्रहतारकाः तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया माम् ब्रुवन्ति जगद्गुरुम् विलज्जमानया यस्य स्थातुमिच्छापथे मुया विमोहिता विकथन्ते ममाहमिति दुर्धियः द्रव्यम् कर्म च कालश्च स्वभावो जीव एव च वासुदेवात्परो ब्रह्मन् न चान्योऽर्थोऽस्ति तत्त्वतः नारायण परा वेदा देवा नारायणाङ्गजाः नारायण परा लोका नारायण परा मखाः नारायण परो योगो नारायण परतपः नारायण परम् ज्ञानम् नारायण परा गतिः तस्यापि द्रष्टुरेशस्य कूटस्थस्याखिलात्मनः सृज्यम् सृजामि सृष्टोऽहम् इच्छयेवाभिचोदितः सत्त्वम् रजस्तम इति निर्गुणस्य गुणास्त्रयः स्थितसर्गनिरोधेषु गृहीता मायया विभोः कार्यकारणकर्तृत्वे द्रव्यगानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तम् माहिनम् पुरुषम् गुणाः स एष भगवान् लिङ्गे त्रिभिरेभिरधोक्षजः स्वलक्षितगतिर्ब्रह्मन् सर्वेषाम् मम चेश्वरः कालम् कर्म स्वभावम् च मायेषु मायया स्वया आत्मन् यदृच्छया प्राप्तम् विभूषोरुसवापदे कालाद् गुणव्यतिकर परिणाम स्वभावतः कर्मणो जन्म महता पुरुषाधिष्ठादभूत् महतस्तु विकुर्वाण रजसत्त्वोपबृंहितात् तमप्रधानस्त्वभवत द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्रिधा वैकारिकतैजस् तामसश्चेत् यद्भिदा द्रव्यशक्तिक्रियाशक्ति ज्ञानशक्तिरिति प्रभो तामसादपि भूतादे विकुर्वाणादभुन्नवः तस्य मात्रा गुणशब्दो लिङ्गम् यद् द्रष्टृदिश्ययो नवसोत विकुर्वाणात् भूतस्पर्शगुणो निलः परान्वयाच्छब्दवांश्च प्राण ओजसहो बलम् वायोरपि विकुर्वाणात् कालकर्म स्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्शवद्वत् तेजसस्तु विकुर्वाणात् असिदम्भो रसात्मकम् रूपवत् स्पर्शवच्चाम्भो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणात् अम्भसो गन्धवानभूत् परान्वयात् सरसस्पर्श शब्दरूपगुणान्वितः वैकारिकान्मनोजज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतोष्वे वह्निन्द्रोपेन्द्रमित्रकाः तेजसास्तु विकुर्वाणान् इन्द्रियाणि दशा भवन् ज्ञानशक्तिक्रियाशक्ते बुद्धिप्राणश्च तेजसो श्रोत्रम् त्वघ्राणदृग्जिह्वा वाग्दोमेड्रङ्ग्रपायवः यदेते सङ्गता भावा भूतेन्द्रियमनोगुणाः यदा यतननिर्माणे न शेकु ब्रह्मवित्तमः यदा संहत्य चान्योन्या भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयम् शस्त्रजुर्ह्यत् वर्षपूगसहस्रान्ते तदण्डमुदकेशयम् कालकर्म स्वभावस्थो जीवो जीवमजीवयत् स एव पुरुषस्तस्मात् दण्डम् निर्भिद्य निर्गतः सहस्रो वर्गग्रीवाक्ष सहस्रानन शीर्षवान् यस्तेहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरध सप्त सप्तोर्ध्वम् जगनाद्दिभिः पुरुषस्य मुखम् ब्रह्म क्षत्रमेतस्य बाहवः उर्वो वैश्यो भगवतः पद्भ्याम् शूद्रोऽव्यजायत भूर्लोक कल्पित पद्भ्याम् भुवर्लोकोऽस्य नाभितः हृदा स्वरलोक उरसा
महर्लोको महात्मनः ग्रीवायाम् जनलोकश्च तपोलोकस्तनद्वयात् मूर्धवे सत्यलोकस्तो ब्रह्मलोकः सनातनः तत्कट्याम् चातलम् क्लिप्तम् उरुभ्याम् वितलम् विभो जानोभ्याम् सुतलम् शुद्धम् जङ्घाभ्याम् तु तलातलम् महातलम् तु गुल्फाभ्याम् प्रपदाभ्याम् रसातलम् पातालम् पादतलत इति लोकमयप्पुमान् भूर्लोकः कल्पितः पद्भ्याम् भुवरलोकस्य नाभितः स्वरलोकः कल्पितो मूर्ध्ना इति वा लोककल्पना इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे पंचमो अध्यायः। अथ षष्ठोऽध्यायः प्रारभ्यते। विराट स्वरूप की विभूतियों का वर्णन। ब्रह्मोवाच वाचाम् वह्निर्मुखम् क्षेत्रम् छन्दसाम् सप्तधातवः हव्यकव्यामृतान्नानाम् जिह्वा सर्वरसस्य च सर्वासूनाम् च वायोश्च तन्नासे परमायने अश्विनो रोषधीनाम् च घ्राणो मोद प्रमोदयो रूपाणाम् तेजसाम् चक्षु दिवः सूर्यस्य चाक्षिणे कर्णो दिशाम् च तीर्थानाम् श्रोत्रमाकाश शब्दयो तद्गात्रम् वस्तु साराणाम् सौभगस्य च भाजनम् त्वगस्य स्पर्शवायोश्च सर्वमेधश्च चैवहे रोमाण्युद्भिज्य जातीनाम् येर्वा यज्ञस्तु सम्भृतः केशश्मश्रुनखास्यस्य शिलालोहाभ्रविद्युताम् बाहवो लोकपालानाम् प्रायसक्षेमकर्मणाम् विक्रमो भूर्भुवः स्वच्छ क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरिश्चरण आस्पदम् अपाम् वेद्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसः शिश्ना उपस्थस्तु प्रजात्यानन्द निवर्तते पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाया निर्दतिर्मृत्यो निरयश्च गुदस्मृतः पराभूतेरधर्मस्य तमसश्चापि पश्चिमः नाड्यो नदनदीनाम् तो गोत्राणामस्ति संहतिः अव्यक्तरससिन्धूनाम् भूतानाम् निधनस्य च उदरम् विदितम् पुंसो हृदयम् मनसा परम् धर्मस्य मम तुभ्यम् च कुमाराणाम् भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मा परायणम् अहम् भवान् भवश्चैव त इमे मुनयोऽग्रजाः सुरासुरनरा नागा खगा मृगसरीसृपाः गन्धर्वाप्सरसो यक्षा रक्षो भूतगणो रगाः पशवः पितरः सिद्धा विद्याज्ञाश्चारणद्रुमाः अन्ये च विविधा जेव जलस्थलनभोकसः ग्रहर्षकेतवस्तारात् तडितस्तनयित्नवः सर्वम् पुरुष एवेदम् भूतम् भव्यम् भवच्च यत् तेनेदमावृतम् विश्वम् वितस्थितमतिष्ठते स्वदिष्णम् प्रजपन् प्राणो बहिश्च प्रतप्यसो एवम् विराज प्रतपंस्तपन्त्यन्तर्बहिः पुमान् सोमृतस्याभयस्येषो मर्त्यमन्नम् यदत्यगात् महिमेश ततो ब्रह्मन् पुरुषस्य दुरत्ययः पादेषु सर्वभूतानि पुंसस्थितिपदो विदुः अमृतम् क्षेममभयम् त्रिमूर्ध्नोद्धाय मूर्धसो पादस्त्रयो बहिश्चासन् अप्रजानाम् य आश्रमाः अन्तस्त्रैलोक्यास्त्वपरो गृहमेदो बृहद्व्रतः श्रुते विचक्रमे विश्वङ् शासनानशने उभे यद विद्या च पुरुषस्तुभयाश्रयः यस्माद्दण्डम् विराट्यज्ञे भूतेन्द्रियगुणात्मकः तद्द्रव्यमत्यगात् विश्वम् गोपिसूर्य इवातपन् यदास्य नाभ्यान्ननिलान् अहमासम् महात्मनः नाविदम् यज्ञसम्भारान् पुरुषावयवादृते तेषु यज्ञस्य पशव सवनस्पतयः कुशाः इदम् च देवयजनम् कालश्चोरुगुणान्वितः वस्तून्योषधया स्नेह रसलोह मृदो जलम् ऋचो यजोंसि सामाने चातहोत्रम् च सत्तम नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रम कल्प सङ्कल्पस्तन्त्रमेव च गतयो मतया श्रद्धा प्रायश्चित्तम् समर्पणम्
पुरुषा वयवैरेते संभारा संभृता मया इति संभृत संभार पुरुषा वयवैरहम् तमेव पुरुषं यज्ञम् तेनैवायजमेश्वरम् ततस्ते भ्रातर इमे प्रजानां पतयो नव अयजन् व्यक्तमव्यक्तम् पुरुषं सुसमाहिताः ततश्च मनवः काले एजरे ऋषयो परे पितरो विबुधा दैत्या मनुष्या क्रतुभिर्भुवम् नारायणे भगवते तदिदं विश्वमाहितम् गृहेत मायो रुगुण सर्गादावगुणः स्वतः सृजामि तन्नियुक्तोऽहम् हरो हरति तद्वशः विश्वम् पुरुषरूपेण परिपाति शक्तिधृक् इति ते विहतम् तात यथेदमनुपृच्छसे नान्यत् भगवतः किञ्चित् भाव्यम् सदसदात्मकम् न भारते मेऽङ्गमृषोपलक्ष्यते न वै क्वचिन् मे मनसो मृषा गतिः न मे ऋषिकाणि पतन्त्य सत्पथे यन्मे हृतो कण्ठ्यवता धृतो हरे सोऽहम् समाम्नामयमस्तपोमयः प्रजापते नामभिवन्दितः पते आस्थाय योगम् निपुणम् समाहित तम् नाद्यगच्छम् यत आत्मसम्भवः नतोऽस्म्यहम् तच्चरणम् समेजुषाम् भवच्चिदम् स्वस्तयन् सुमङ्गलम् यो ह्यात्ममाया विभुवम् स्म पर्यगात् यथा नभः स्वान्तमथा परे कुतः नाहम् न योऽयम् यदृताम् गतिम् विदो न वामदेव किमुता परे सुराः तन्मायया मोहितबुद्धयस्त्विदम् विनिर्मितम् चात्मसमम् विचक्ष्महे यस्यावतार कर्माणि गायन्ति यस्मदादयः नयम् विन्दति तत्त्वेन तस्मै भगवते नमः स एष आद्य पुरुषः कल्पे कल्पे सृजत्यत आत्मात्मन्यात्मनात्मानम् संयच्छति च पाति च विशुद्धम् केवलम् ज्ञानम् प्रत्यक् सम्यगवस्थितम् सत्यम् पूर्णमनाद्यन्तम् निर्गुणम् नित्यमद्वयम् ऋषे विदन्ति मुनय प्रशान्तात्मेन्द्रियाशया यदा तदेवासत्तके तिरोधीयेत विप्लुतम् आद्योऽवतार पुरुषा परस्य कालस्वभावा सदसन्मनश्च द्रव्यम् विकारो गुण इन्द्रियाणि विराट्सुरास्नास्तु चरिष्णुभुम्नः अहम् भवो यज्ञ इमे प्रजेशा दक्षादयो ये भवदादयश्च सरलोकपाला खगलोकपाला नृलोकपालास्तललोकपालाः गन्धर्वविद्याधरचारणेशा ये यक्षरक्षो रगनागनाथा ये वार्षीणाम् वृषभा पितॄणाम् दैत्रेन्द्रसिद्धेश्वर दानवेन्द्र अन्ये च ये प्रेतपिशाच भूत कुष्माण्डयादोगमृपक्षधीशा यत् किम् च लोके भगवन्महस्व दोजासहस्वद्बलवक्षमावत् श्रीर्विभूत्यात्मवदद्भुतार्णम् तत्त्वम् परमरूपवदस्वरूपम् प्राधान्यतो यान्नृस आमनन्ते लीलावतारान् पुरुषस्य भुम्नः आपीयताम् कर्णकषायशोषा ननु क्रमिष्येत इमान् सुपेशान् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे षष्ठो अध्यायः। अथ सप्तमोऽध्यायः। भगवान के लीलावतारों की कथा। ब्रह्मोवाच यत्रोद्यताक्षततलोद्धरणाय बिभ्रत् प्रौढिम् तनुम् सकलयज्ञमये मनन्तः अन्तर्महार्णव उपागतमादिदैत्यम् तम् दंष्ट्रियाद्रिमिव वज्रधरो ददार जातो रुचेरजनयत् सुयमानसुयज्ञ आकोति सोऽनुरमनारथ दक्षिणायाम् लोकत्रयस्य महमते महरध्यतार्तिम् स्वायम्भुवेन मनुना हरिरित्यनुक्तः जज्ञे च कर्दमगृहे द्विजदेवहूत्याम् स्त्रीभिः समम् नवभिरात्मगतिम् स्वमात्रे ऊचययात्मशमलम् गुणसङ्गपङ्कम् अस्मिन् विधूय कपिलस्य गतिम् प्रपेदे अत्रेरपत्यमभिकाङ्क्षत आहतुष्टो दत्तो मयाहमिति यद् भगवान् स दत्तः यत्पादपङ्कज परागपवित्रदेहा यो गर्दिमापुर्भये यदुहे हयाद्याः तप्तम् तपो विविधलोकसृक्षया मे आदोसना स्वतपसा सचतो सनोऽभूत् प्राकल्पसम्प्लव विनष्टमिहात्मतत्त्वम् सम्यग् जगादमुनयो यदतक्षदात्मन् धर्मस्ति दक्षतु हितर्यजनिष्टमूर्त्याम् नारायणो नर इति स्वतपप्रभावः
दृष्ट्वात्मनो भगवतो नियमावलोपम् देव्यस्त्वनङ्गप्रतना घटितुम् न शेकुः कामम् दहन्ति कृतिनो ननु रोषदृष्ट्या रोषम् दहन्तमुत तेन दहन्तयम् सोऽयम् यदन्तरमलम् प्रविशन् बिभेते काम कथम् न पुनरस्य मनस्त्रयेत विद्या सपत्न्युदितपत्रिभिरन्ति राज्ञो बालोऽपि सन्नुपगतस्तपसे बनाने तस्मा अदाद्ध्रुवगतिम् गृणते प्रसन्नो दिव्यास्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेनमुत्पथपुगतम् द्विजवाक्यवज्र विप्लुष्टपौरुषभगम् नियते पतन्तम् तत्त्वार्थितो जगति पुत्रपदम् च लेभे दुग्धा वसूनि वसुधा सकलानि येन नाभेरसा वृषभ आस सुदेवि सूनो यो वै चचार समदृग्जडयोगचर्याम् यत पारमहंस मृषया पदमानमन्ते स्वस्थ प्रशान्तकर्ण परिमुक्तसङ्गः सत्रे ममास भगवान् हयसीरसाथो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मखमयोऽखिलदेवतात्मा वाचो बभुवरुषते स्वसितो न हस्ता मत्स्यो युगान्तसमहे मनुनोपलब्धः क्षोणीमयो निखिलजीवनिकायकेतः विस्रंसितानुर्वये सलिले मुखान्मे आदाय तत्र विजहार हवेदमार्गान् क्षीरोदधावमरद्दानवयूथपानाम् मुन्मत्नताममृतलब्धय आदिदेवः पृष्ठेन कच्छपवपुर्विदधार गोत्रम् निद्राक्षणोद्रिपरिवर्तकशाणकण्डो त्रयविष्टपोरुहृभया सह नृसिंहरूपम् कृत्वा भ्रमद्भ्रकुटिदष्ट्रकरालवक्त्रम् दैत्येन्द्रमासु गदयाभिपतन्तमारा दूरो निपात्य विदधार नखे स्फुरन्तम् अन्तःसरस्योरुद्बलेन पदे गृहेतो ग्राहेण योथपतिरम्बुजहस्त आर्तः आहेतमादिपुरुषाखिललोकनाथ तेथस्त्रवश्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरणार्थिनमप्रमेय चक्रायुधापतगराज भुजातिरूढः चक्रेण नक्रवदनम् विनिपाट्य तस्मात् हस्ते प्रगृह्य भगवान् कृपयोज्जहार ज्यायान् गुणैरपरजोऽप्यधिते सुतानाम् लोकान् विचक्रम इमान् यदथाथितज्ञ क्ष्माम् वामनेन चक्रुहे त्रिपदच्छलेन याञ्चामृते पथचरन् प्रभुभिर्न चाल्यः नार्थो बलेरयमुरुक्रमपादशौचम् आपशिखाधृतवतो विबुधाधिपत्यम् यो वै प्रतिश्रुतमृतेन चिकीर्षदन्या दात्मानमङ्गशिरसा हरयेऽभिमेने तुभ्यम् च नारदभृशम् भगवान् विवृद्ध भावेन साधु परितुष्ट उवाच योगम् ज्ञानम् च भागवतमात्मसतत्त्वदीपम् यद्वासुदेव शरणा विदुरञ्जसैव चक्रम् च दिक्षुविहितम् दशसु स्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसुदमम् व्यदधात्स्वकीर्तिम् सत्ये त्रिपिष्ठ उशतीम् पृथयश्चरित्रे धनवन्तरिश्च भगवान् स्वयमेव कीर्ति नाम्ना नृणाम् पुरुरजाम् रुज आशुहन्ति यज्ञे च भागममृतायुरवावृन्धा आयुश्च वेद मनुष्यास्यवतीर्यलोके छत्रम् छयाय विधिनोपभृतम् महात्मा ब्रह्मद्रुगुञ्जितपथम् नरकार्तिलिप्सु उद्धन्त्य सावव कण्टकमुग्रवीर्य श्रीसप्तकृत्व उरुधार परस्वधेन अस्मत्प्रसाद सुमुख कलया कलेश इक्ष्वाकुवशम् अवतेज्य गुरोर्निदेशे तिष्ठम् वनम् सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आटिमार्च्छत् यस्मा अदा ददुद्रोधभयाङ्गवेपो मार्गम् सपद्य रिपुरम् हरवददिदक्षो दूरे सुरिन्मथितरो सशोषोणदृष्ट्या तातप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्णमहेन्द्रवाह दन्तरविडम्बितककुब्जुष ऊढसासम् सद्योत्सुभे सह विनेशसिदारहर्तु विस्फुर्जितैर्धनुष उच्चरतोऽधिसैन्ये भूमे सुरेतरवरोथ विमर्दितायाः क्लेशव्ययाय कलयासित कृष्णकेशः जातः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणम् यद्लौकिकाया स्त्रैमासिकस्य च पदा शकटोपवृत्तः यदरिङ्गतान्तर्गतेन दिविस्पृशोर्वा उन्मूलनम् तितरथार्जुनयोर्न भाव्यम् यद् वै व्रजे व्रजपशुन् विशतोपयेतान् पालः त्वजजेव यदनुग्रह दृष्टिभृष्टा यच्छुद्धहेति विषयवेद्य विलोल जिह्वा
उच्चाटयस्य दुर्गम् विहरन् हृदिन्याम् तत्कर्म दिव्यमियन्निश निःशयानम् दावाग्निना शुचिवने परिदह्यमाने उन्निश्यसि व्रजमतो वसितान्तकालम् नेत्रे प्रधाय सबलोऽग्निदिगर्म्यवीर्यः गृहीत यद्यदुपपन्द्यममुष्य माता सुलभम् सुतस्य न तु तत्तवदमुष्य माते यजृम्भितोऽस्य वदने भवनान्य गोपे संव्यक्ष शङ्कितमना प्रतिबोध्यसासेत् नन्दम् च मोक्षति भयात् वरुणस्य पाशात् गोपान् विलेशुपिहितान् मयसूनुना च अन्यापृतम् निशशयान्नमतिश्रमेण लोकम् विकुण्ठमुपनेष्यति गोकुलम् स्म गोपैर्मखे प्रतिहते व्रज विप्लवाय देवेऽभिवर्षति पशून् कृपया रिरिक्षुः धर्तोच्छिलीन्द्रमिव 7 दिनानि 7 वर्षो महेन्द्रमनघे ककरे सलेलम् क्रीडन् वने निश निशाकर रश्मि गौर्याम् रासोन्मुखः कलपादयत मूर्छितेन उद्दीपित स्मर रुजाम् व्रजभिर्वजूनाम् हर्तुर्हरिष्यति शिरोधनदानुगस्य ये च प्रलम्ब खर दुर्दुरकेश्यरिष्ट मल्लेव कंस यमना कुजपौण्ड्रकाद्याः अन्ये च शाल्व कपिबल्बल दन्तवक्त्र सप्तोक्ष शम्बर विदोरथ रुक्मि मुख्याः ये वा मृदे समितिशालिन आत्तचापाः काम्बोज मत्स्य कुरुकैकय सृञ्जयाद्याः यस्यान्तदर्शनमलम् बलपार्थ भीम व्याजव्ययेन हरिणान्लयम् तदीयम् कालेन मीलधियामवमृश्यनृणाम् स्तोकायुषाम् स्वनिगमो बत दूरपारः आविर्हितस्त्वनुयुगम् स हि सत्यवस्त्याम् वेदद्रुमम् विटपशो विभजिष्यति स्म देवद्विषाम् निगमवर्त्मनि निष्ठितानाम् पूर्भिर्महेन विहिताभिरदृश्यमूर्तिभिः लोकान् घ्नताम् मतिविमोहमति प्रलोभम् वेषम् विदाय बहुभाष्यत औपधर्म्यम् यर्हाल्लये स्वसि सताम् न हरे कथा स्युः पाखण्डिनो द्विजजना वृषला नृदैवा स्वाहा स्वदा वश्रति सस्गिरो न यत्र शास्ता भविष्यति कलिर्भगवान् युगान्ते सर्गे तपोहमृषयो नवये प्रजेशाः स्थाने च धर्ममखमन्वमरान्नवेशा अन्ते त्वधर्महरमन्युवशासुराद्या माया विभूतय इमा पुरुषक्तिभाजः विष्णुर्नुवेद्यगणनाम् कथमोर्हतेह यः पार्थिवान्यपि कविर्विममे रजांसे च स्कम्बयस्वरः सास्खलतांस्त्रिपृष्ठम् यस्मात्र साम्य सदनात् गुरुकम्पयानम् नान्तम् विदाम्यहमये मुनयोग्रजास्ते मायाबलस्य पुरुषस्य कुतो परे ये गायन गुणान् 10 आदिदेव शेषोऽधुनापि समवस्यपि नास्य पारम् येषाम् स एव भगवान् दययेदनन्तः सर्वात्मना श्रियपदो यदि निर्व्यलेकम् ते दुस्तरात्मति तरन्ति च देवमायाम् नैषाम् ममाहमिति धीष्व श्रृगालभक्षे वेदाहमङ्गपरमस्य हि योगमायाम् योऽयम् भवश्च भगवानथ दैत्यवर्यः पत्नीम् मनोस च मुनश्च तदात्मजाश्च प्राचीन बर्हिर्षभुरङ्ग उत ध्रुवश्च इक्ष्वाकुरैलमुकुटुण्ड विदेह गाधे रघुवंबरीश सगरा गयनाहुषाद्या मान्धात्रलर्कशतधन्वनुरन्ति देवा देवव्रतो बलिरमूर्तयरोद्दिलीपः